वस्तुतः परीक्षणस्य बहवः स्तराः भवन्ति। अत्रापि मम परीक्षणं जायमानमस्ति। मम साक्षात् कक्षाध्यापिका श्रीमती नमिता मित्तल महोदया वर्तते। अस्याः पुरतः अधुना परीक्षायै अहं समुत्तिष्ठितः। एषा संगणकविज्ञानस्य विशेषज्ञा वर्तते, किन्तु सम्यक् संस्कृतेन वदति, अस्मान् शृणोति, पुनः आवश्यकतायाः सत्यां मार्गनिर्देशनमपि करोति। तामपि प्रणम्य विषयं प्रति आगच्छामः। साक्षात् यः आरभ्य बहवः अंशाः भवद्भिः श्रुताः अनुवादस्य सन्दर्भे। येषां चर्चा आचार्यैः चर्चा कृता, तस्मिन् सन्दर्भे पुनः पृष्ठपेषणं न कुर्मः। केचन अंशाः इतोपि अस्माभिः अवधेयाः। अनुवादस्य वस्तुतः बहवः प्रकाराः भवन्ति। सद्य एव प्रधानमन्त्रिणः कापि यात्रा अभवत् फ्रांस देशस्य, अमेरिका देशस्य। ते फ्रांस देशीयाः ये सन्ति ते हिंदी भाषां न अवगच्छन्ति, अमेरिका देशीयाः अपि न अवगच्छन्ति। वयम् अमेरिका देशस्य आंग्ल भाषां न अवगच्छामः। भारते आंग्ल भाषायाः यत् स्वरूपं चलति ब्रिटिश इंग्लिश वयं जानीमः। आंग्ले किञ्चित् तत्र भेदः भवति कश्चन। मन्ये 25% शब्दानां विभेदः दृश्यते। साहित्यं यदि पठामः चेत् द्रष्टुं शक्नुमः। तर्हि कश्चन फ्रांसीस् जनः भवति, यः हिन्दीमपि जानीयात्, सः तेषां ये राष्ट्रनेतारः सन्ति तान् श्रुत्वा साक्षात् तेषां विचाराणाम् अनुवादं कृत्वा प्रस्तौति। तन्निमित्तं कालः न भवति, सः शब्दकोशं द्रष्टुं न शक्नोति। तर्हि अनुवादस्य सोऽपि कश्चन भेदः वर्तते। वयमपि अत्र अनुवादं कुर्मः। 5 अथवा 6 वाक्यानि ह्यः अस्माभिः अनुदितानि सर्वैरपि। तन्निमित्तं होरात्मकः कालः आसीत्। वयम् अत्र चर्चां तथा कुर्मः यत् भवन्तः सर्वेपि सम्यक् संस्कृतम् अवगच्छन्ति। यतोहि अनुवादे तैः एव अनुवादस्य अस्यां कार्यशालायां तैः एव आगन्तव्यम् आसीत्, ये आदौ संस्कृते अनुवादशैलीं, अनुवादस्य प्रक्रियां च जानन्ति। अत एव ह्यस्तनः यः पाठः आसीत् तत्रापि भेदः आसीत्। कश्चन सम्प्रत्ययस्य क्वचित् अवबोधः करणीयः आसीत्, क्वचित् प्रभावशील्यता ज्ञातव्या आसीत्, क्वचित् तद् ऐतिह्य इतिवृत्तस्य गहनाध्ययनम् आवश्यकम् आसीत्। तथा अतः तमेव स्तरं हृदि निधाय अहमपि परिचर्चां करोमि। भवन्तः सर्वे संस्कृतम् अवगच्छन्ति इति कृत्वा। तर्हि द्विधा तु अत्र अस्माभिः अवसरः दृष्टः। एकत्र कश्चन राजनेता वदति, स्वीयां भाषां सह तन्निमित्तं प्रयुङ्क्ते, अनुवादकः तस्याः भाषायाः अनुवादं कृत्वा अन्यस्मै श्रावयति। सोऽपि अनुवादस्य स्तरः द्वितीयः अस्माकं स्तरः। तृतीयः ये संवादं प्रस्तुवन्ति, संवाददातारः, तेषाम् अपि कापि शैली भवति। सर्वे शब्दाः तैः तद्वदेव न स्वीकरणीयाः भवन्ति। तर्हि सोऽपि अनुवादस्य कापि शैली। कथां पठामः, काव्यं पठामः, सर्वत्र अनुवादस्य शैली भिन्ना भिन्ना वर्तते। अतः अनुवादस्य केचन सिद्धान्ताः सन्ति प्रकारस्य। तेषां विषये परिचर्चां कुर्मः। आदौ सिद्धान्तान् पश्यामः। सर्वप्रथमं वर्तते विधेयता सिद्धान्तः। विधेयता इत्युक्ते यस्य अंशस्य अनुवादः क्रियते तस्य अंशस्य रचनायाः अथवा ग्रन्थस्य विधा का, विधि कीदृशी वर्तते इति, विधि कीदृशः वर्तते इति, विधा का। यथा कथा, उपन्यासः, आख्यायिका इति भेदाः अत्र सन्ति। तर्हि
अनुवाद प्रसंगे अपि आदौ अस्माभिः ज्ञातव्यं कृतिकारस्य शैली का वर्तते। अत्रापि अवधेयं रचयिता पृथक् वर्तते, लेखकः पृथक्, ग्रंथकर्ता पृथक् भवति, लेखकः अन्यः भवति, भेदस्तु वर्तते। यथा गणेशः, गणेशः महाभारतस्य लेखकः अथवा रचयिता? रचयिता कः? भेदः जायते। तद्वदेव अस्माभिः अवधेयम् अनुवाद प्रसंगे यत् रचयिता यः वर्तते तस्य सम्मतिः का वर्तते। पुनः केनापि लेखकेन यदि सः विषयः प्रस्तोतव्यः, भाष्यकाराः ये सन्ति, टीकाकाराः ये सन्ति, ते सर्वेपि वस्तुतः अनुवादकाः। स्वीयां शैलीं स्वीकृत्य ते तत्तद् अंशानाम् अनुवादं, व्याख्यां, भाष्यं वा कृतवन्तः। अतः विधेयता सिद्धान्तः निगदति यत् सर्वादौ अस्माभिः ग्रंथकर्तुः शैली ज्ञातव्या, ग्रंथस्य आद्योपान्तम् एकवारम् अध्ययनं करणीयम्। बहूनां ग्रन्थानां विषये अस्माभिः श्रुतमस्ति, एकेनैव लेखकेन सम्पूर्णं न लिखितम् इति। तादृशाः ग्रन्थाः सन्ति। काव्यप्रकाश सन्दर्भे एतादृशी शंका जायते न वा? तत्र लेखकः एक एव अथवा इतोपि परिवर्तितः? पुनः कालभेदेन एकस्यैव लेखकस्य कृतिषु भेदः दृश्यते। यथा कालिदासस्य रचनां पश्यामः, कति कृतयः? सप्तसु समाना भाषा, द्वित्रां तु प्रायः सर्वेपि पठितवन्तः स्युः। अतः विधेयता एषा अपि वदति, यदि समीक्षणं करणीयं केनापि अनुवादकेन, तर्हि एकम् अंशं स्वीकृत्य एकः ग्रन्थः अधीतः तदाधारेण अन्यस्य ग्रन्थस्य सन्दर्भे भाष्यं न लेखनीयम्। किमर्थं? विधेयता सिद्धान्तः वदति तस्य पुस्तकस्य विधिः यादृशः वर्तते तद्वदेव अनुवादः प्रस्तोतव्यः। पुनः मूलभाषायाः लक्षितभाषायाश्च स्वरूपं ज्ञातव्यम्। यः आचार्यैः उपस्थापितमासीत्, मूलभाषा इत्युक्ते यतः अनुवादः क्रियते। पुनः लक्षित भाषा, यस्यां भाषायाम् अनुवादः करणीयः। उदाहरणार्थं हिंदी भाषायाः रचना विधानं यद् वर्तते तत् पृथक् वर्तते। आंग्ल भाषायाः अथवा संस्कृतस्य रचना विधानं पृथक् वर्तते। तद्वदेव शब्दाः अत्र न स्थापितुं शक्यन्ते। अतः एव उभयत्र अनुवादकस्य गतिः भवेत्। मूलभाषा संदर्भे संदर्भः कुतः स्वीकृतः, यस्य ग्रंथकर्तुः रचना वर्तते तस्य सांस्कृतिकी पृष्ठभूमिः कीदृशी आसीत्, भौगोलिकी पृष्ठभूमिः कीदृशी आसीत्। भवन्तः जयपुरे हिंदी भाषायाः प्रयोगं दृष्टवन्तः, तदाधारेण संस्कृतज्ञाः संस्कृतस्य प्रयोगं कुर्वन्तः भवन्ति। यथा अत्र प्रथम भूतलं, प्रथमतलं, द्वितीयतलम् इति वदन्ति। दक्षिणदेशे गच्छन्तु, तत्र प्रथमः अट्टः, द्वितीयः अट्टः इति प्रयोगः भवति। किमर्थं? देशकालेन सः प्रयोगः कृतः, तद् भौगोलिक परिस्थितिः, सांस्कृतिक परिस्थितिः अपि अवलोकनीया। अतः सरलेन सह ह्यः वस्तुतः सरलं संस्कृतं किम् इति अस्माभिः ज्ञातम्। इतोपि कश्चन अंशः वर्तते, मानकं किम्। मानकता अपि रक्षणीया। मानकता इत्युक्ते आङ्ग्लस्य स्टैण्डर्डैज् शब्दस्यैव हिंदी अनुवादः वर्तते। स्टैण्डर्ड् इत्युक्ते सर्वेषां कृते प्रयोगार्हः भवेत्। बहु क्षेत्रेषु तेषां प्रयोगः, विस्तृतक्षेत्रेषु शब्दानां प्रयोगः भवेत्। केचन शब्दाः लघु लघु क्षेत्रेषु प्रयुज्यन्ते, तेषामेव शब्दानां प्रयोगः यदि पुस्तकेषु क्रियते चेत् सर्वेषां बोधः न जायेत।
अतः मूलभाषा या वर्तते, मूलभाषा यतः अनुवादः, लक्षितभाषा या वर्तते उभयोः तत्स्वरूपं किं तद् ज्ञातव्यम् इति विधेयता सिद्धान्तः। पुनः अत्र मूलभेदः रक्षणीयः। मूलभेदः इत्युक्ते आकृतिः यादृशी वर्तते। आकृतिः यादृशी इत्युक्ते गद्यस्य पद्ये यदि अनुवादः करणीयः चेत् तत्तु विधानस्य परिवर्तनं जायते, किन्तु गद्येपि गद्यलेखनस्य आख्यानं भवति, तद् कथाः भवन्ति, उपन्यासः भवति, इत्येतेषु भेदाः तु सन्ति। यथा उपन्यासात्मिका कापि शैली वर्तते, कथा प्रसंगे सा शैली न स्वीकरणीया। भवन्तः उपन्यासमपि अधीतवन्तः स्युः, कथामपि अधीतवन्तः स्युः। हिंदी साहित्यस्य उत्तमः लेखकः प्रेमचन्द्रस्य विषये सर्वे पठितवन्तः। मानसागरं तस्य सम्पूर्णं सागरमेव वर्तते कथानकस्य, तस्य उपन्यासाः अपि सन्ति बहवः। उपन्यासे किं भवति, बहु न वस्तुतः तद् नाट्यशास्त्रस्य ये अंशाः सन्ति, बीज बिंदु पताकाख्य प्रकरी कार्य, तेषां सर्वेषां सन्निवेशः द्रष्टुं शक्यते। मध्ये मध्ये एकैकम् अंशं स्वीकृत्य किमपि एकं वृत्तान्तं चलति, अनन्तरं द्वितीयस्य वृत्तान्तस्य पुनः उपस्थापनं भवति, तृतीये पुनः उभयोः समायोजनं भवति। सा शैली उपन्यासात्मिका। कथायां किं भवति, आरम्भतः अन्तिमं यावत् समान संदर्भः चलति। अतः आकृतिः यादृशी वर्तते, तत्र आकृतौ बहु किमपि परिवर्तनं न करणीयम्। शैल्याः आधारेण अयं सिद्धान्तः निगदति यत् यादृशी शैली मूल आलेख्ये वर्तते, मूल साहित्ये वर्तते, तां शैलीं स्वीकृत्य एव अग्रे प्रवर्तितव्यम्। पुनः संवादः आचार्यैः ह्यः चर्चा विहिता एव। प्रतिबिंबवत् भवेत्। प्रतिबिंबः कः, दर्पणे स्वकीयं स्वरूपं प्रतिनित्यं पश्यामः, तदेव दृश्यते यद् वर्तते। किन्तु लेखन शैल्यां तादृशाः प्रयोगास्तु न भवितुम् अर्हन्ति। अग्रे वयं पश्यामः। यथा कश्चन शब्दः वर्तते, राष्ट्रपतेः वस्तुतः योग्यता निर्धारणार्थं संविधाने केचन अंशाः प्रदत्ताः। सः भारतस्य नागरिकः भवेत्, 35 वर्षीयः भवेत्, तृतीयः किं, पागल अथवा दिवालिया न हो। अधुना दिवालिया शब्दस्य संस्कृतं किं भवेत्? तर्हि प्रतिबिम्बवत् शब्दाः समागच्छेयुः। आदौ तु वाक्यस्य साक्षात् अर्थः ज्ञायते, किन्तु एतादृशाः शब्दाः आगच्छन्ति चेत् उन्मत्तता भी लिखितुं शक्यते, उन्मत्तः न भवेत् इति। दिवालिया इत्यस्य कृते धनहीना, साक्षात् लेखनीयमासीत्, धनविहीनः न भवेत्, सर्वकारेण पूर्तिः करिष्यते, तदेव कार्यं वर्तते। अस्तु, अग्रे चर्चा करिष्यति। तर्हि प्रतिबिम्बः इत्युक्ते यद्यपि अस्माभिः अवधेयं प्रतिबिम्बवत् शब्दानाम् उपस्थापनं स्यात्। ये शब्दाः मूलकृतौ सन्ति तद्वदेव शब्दाः अत्रापि लेखनीयाः, किन्तु मुखं तु दर्पणे सम्यक् द्रष्टुं शक्यते, शब्दाः तद्वदेव न लिखितुं शक्यन्ते। किन्तु तत्र अवधेयं यत् प्रायशः स एव भागः अनुसरणीयः। पुनः आलेख्यवत्, आलेख्यवत् यथा चित्रं भवति। कालिदासस्य कीर्तिं सर्वे जानन्ति, पठितवन्तः। सः लिखति, आत्मानं ते चरणपतितुं यावदिच्छामि। किमस्ति? धातुरागैः शिलायां त्वामालिख्य प्रणयकुपितां धातुरागैः शिलायाम् आत्मानं ते चरणपतितुं यावदिच्छामि कर्तुं। बहवः साहित्यिकाः सन्ति, ते जानन्ति। अत्र कीदृशं लिखति, सर्वे प्रायः शृण्वन्ति। धातुरागैः शिलायां त्वदीयाम् आकृतिं तद् विलिख्य त्वाम् आलिख्य। कुत्र आलिख्य? कथं, किं शिलायां लेखनं करोति? न, आकृतिं निर्माति। तर्हि आलेख्यवत् तद्वदेव
भवान् केवलं पठित्वा एव तथा तं दृश्यं वस्तुतः द्रष्टुं शक्नोति, साक्षात् नास्ति तथापि। त्वां धातुरागैः त्वाम् आलिख्य आत्मानं ते चरणपतितुं यावदिच्छामि कर्तुं, ते चरणपतितुं यावत् आत्मानम् इच्छामि, अश्रुस्तावत् मुहुरुपचितै दृष्टिरालुप्यते मे, क्रूरस्तस्मिन्नपि न सहते संगमं नौ कृतान्तः। कीदृश लिखति, तादृशः क्रूरः वर्तते विधाता। साक्षात् तु अस्माकं मेलनं न जायते, किन्तु शिलायां यदि तव चित्रं निर्माय ते चरणपतितुं कर्तुम् इच्छामि, तर्हि सः क्रूरः अत्रापि नः संगमं न स्वीकरोति, अस्माकं संगमं न स्वीकरोति। तर्हि केवलं एतस्य आलेखः यदि भाषान्तरे परिवर्तनमपि स्यात्, अस्माभिः तदपि अवधेयं, टीका अथवा भाष्य लेखनमपि अनुवादः एव, सा परम्परागत पद्धति वर्तते। तादृशः एव शब्दाः अनुवादे अपि प्रयोक्तव्याः, येन मूलकृतौ यथा बिम्ब प्रतिबिम्बवत् आलेख्यवत् अंशाः समागच्छन्ति, तावदेव अत्रापि आगच्छेत्। 3D भवति अद्यत्वे, थर्ड डायमेंशन। एकं तु भीतिः वर्तते, भीत्यां चित्रं भवति, इतोपि अत्र भारतस्य, अखण्ड भारतस्य स्वरूपं निर्मितमस्ति, तत् किमस्ति, 3D अस्ति। तर्हि आलेख्यवत् इत्युक्ते तदेव 3D वत् स्यात्। अक्षराणि, चित्राणि, अंशाः साक्षात् स्मृतौ समागच्छेयुः, स्फुरन्तः भवेयुः, तदेव आलेख्यवत्। पुनः तुल्यदेहिवत्, तुल्यदेहिवत् अत्र चलचित्रेषु चिंकी मिंकी समागच्छन्ति, सर्वे दृष्टवन्तः सन्ति च। कः वदति का चिंकी का मिंकी, एकः अन्यं वदति, तेषाम् आकृतिं पश्यन्तु, समानता तादृशी वर्तते। अतः अक्षराणि, शब्दाः अपि तुल्यदेहिवत् अनुवादप्रसङ्गे अपि समागच्छेयुः। सर्वे दृष्टवन्तः, भेदः कर्तुं शक्यते किं, बहु कश्चन ध्यानम् अवधानं ददातु, अयं सः, अयम् एषा सा तदा भवितुम् अर्हति, नो चेत् न। तर्हि तुल्यदेहिवत् तद्वदेव अत्रापि शब्दाः, अस्माभिः बहुधा प्रयोगः श्रुतः, मघवा मूलं बिडौजा टीका इति श्रुतमस्ति न। तादृशाः प्रयोगाः न भवेयुः अनुवादे। कथं भवेयुः, तुल्यदेहिवत्। अतः प्रतिबिम्बवत् आलेख्यवत् तुल्यदेहिवत् च संवादः स्यात्, तदा एव मूलकृतौ यादृशः विषयः उपस्थापितः तद्वदेव अनुवाद प्रसंगे उपस्थापितुं शक्यते। पुनः तृतीयः सिद्धान्तः निगदति, आनन्ददायकता स्यात्। तादृशः भारः न समागच्छेत्। पठामः, अनुवादं पठित्वा यदुना भवन्तः, सः महोदय वर्तते, संविधानस्य तस्य द्विविधं पुस्तकं समागच्छति। दुर्गादत्त बसु, DT बसु महोदयानां संविधानं पश्यन्तु, यैः वस्तुतः संविधानस्य अन्तिमं तत् पुस्तकमिति मन्यत्वा पठनीयं। तस्य आङ्ग्ले अपि वर्तते, हिंदी संस्करणं पठ्यन्तु। हिंदी संस्करणं पठित्वा कापि स्पष्टता न जायते, यत् किं वक्तुं वाञ्छति तदपि त्यजन्तु। ये शिक्षाशास्त्रिणः सन्ति अथवा एकादशकक्षायाः मनोविज्ञानस्य पुस्तकं पठन्तु। हिंदी भाषायाम् अनुदितं पुस्तकं पठित्वा अधुना किं वक्तुं वाञ्छति लेखकः, तन्निमित्तम् आदौ आङ्ग्लं पठनीयं भवति, तदा बुद्धो एतद् कथितुं वाञ्छति। अद्यैव गत NCERT इत्यस्य वेबसाइट मध्ये वर्तते, पठन्तु। बहूनि तादृशानि पुस्तकानि सन्ति, येषां विविधभाषासु अनुवादः वर्तते। अनुवादः तादृशः नास्ति यत् आनन्ददायकता मूले यादृशी वर्तते, सा आनन्ददायकता अनुवादेपि स्यात्। अतः अयं सिद्धान्तः निगदति यत्
अनुवादे अपि तादृशी एव आनन्ददायकता स्यात्। जूलियस् सीजर् सर्वे पठितवन्तः भवेयुः प्रायः, स्नातक स्तरे अथवा इतोपि निम्न स्तरे केषुचित् राज्येषु चलति। तत्र प्रायशः तस्य हिंदी संस्करणमपि लभ्यते, शेक्सपियर महोदयानां प्रसिद्धम्। आङ्ग्लस्य अनुवादं पठन्तु, सहसा बोधस्तु जायते, किन्तु अस्माकम् एव पुस्तकं मनोविज्ञानम् अथवा तत्तद् अन्यत् पठन्तु, हिंदी संस्करणम् आङ्ग्ल संस्करणं, मूलं यद् वर्तते तत्रैव बोधः जायते, अनुवादे सबोधः न जायते। यद्यपि भाषायाः या शैली भवति सा तु वदति मूलां भाषाम् एव तद् अभिप्राय प्रकटने समर्था, मूला भाषा एव, अनुवादे न। तथापि अनुवादः अनिवार्यत्वेन करणीयः चेत् किम् आनन्ददायकता अपि रक्षणीया। पुनः परिहारः। परिहारः कः? प्रयुक्त शब्दस्य कोष्ठके उल्लेखः करणीयः। प्रयुक्त शब्द इत्युक्ते एकः शब्दः वर्तते शर्त। शर्त यह है कि एतस्य संस्कृतं किं भवति? अधुना सर्वकारेण भारतीय संविधानस्य अनुवादः कृतः, कारितः वा, समिति कापि वर्तते, तया समित्या कृतं। तर्हि तत्र बहवः तादृशाः शब्दाः समागताः। एतेषां शब्दानां संस्कृतं वस्तुतः शब्दकोशेषु तया रीत्या न वर्तते। अतः परिहार प्रसंगे एतस्य संस्कृतं तत्र लिखितं वर्तते संविधाने प्रतिबन्धः। किन्तु प्रतिबन्धः इत्युक्ते शर्त एव कथं ज्ञातुं शक्यते? तर्हि कोष्ठके लेखनीयं। प्रतिबन्धः इत्युक्ते शर्त, तद् हिंदी भाषायाः न वर्तते। शर्त वस्तुतः फारसी भाषायाः, उर्दू भाषायां प्रयोगः वर्तते। पुनः एतत् शर्त इत्थमेव लिख्यते तदपि न ज्ञायते, यतो आरबिक् तेषां लिपिः वर्तते, फारसी भाषा वर्तते, उर्दू भाषायां प्रयोगः दृश्यते। हिन्द्यां वयं शर्त मत्वा एतस्य प्रयोगम् अधुना संस्कृते कुर्मः। तर्हि प्रतिबन्धः आदौ लेखनीयः, कोष्ठके किं लेखनीयं? तयोः परिहार, परिहर्तव्यः। यदि दोषः कश्चन वर्तते, अनुवादस्तु करणीयः एव, संविधानस्य अनुवादः अपेक्ष्यते। तर्हि किम्? एतादृशानां शब्दानां। पुनः सः शब्दः समागतः अधुना, दिवालिया। दिवालिया जानन्ति कः भवति? दीपावली तु जानन्ति, दीपावली सर्वे जानन्ति। मद्गुरवः अधुना परिसर निदेशकाः सन्ति अत्र, आचार्य सुदेश कुमार शर्मा, ते एव कक्षायाम् अस्मान् तद् बोधितवन्तः। तदारभ्य वयमपि जानीमः, ततः प्राक् न जानन्तः आसन्। दिवाली इत्युक्ते दीपं ज्वाल्यते रात्रौ चेत् दिवाली। आदौ प्राच्यपरम्परायां यदि कश्चन ऋणं स्वीकरोति स्म, पुनः प्रदातुं तस्य पार्श्वे धनं न भवति स्म, तर्हि सः दिवा एव स्वस्य गृहस्य पुरतः दीपं ज्वालयति स्म। अधुना तु प्रकाशः वर्तते, दिनं वर्तते, किमर्थं दीपं ज्वालितम् इति? तर्हि यः ऋणं दत्तवान् आसीत् सः यदि आगच्छति स्म, पुनः प्रत्यावर्तयितुं प्रत्यावर्तयतु इति वक्तुं सः केवलं दीपं दृष्ट्वा निर्गच्छति स्म। एतस्य गृहस्य पुरतः दीपं ज्वाल्यते इत्युक्ते दिवालिया अभवत्। अधुना ऋणं दातुं सः समर्थः नास्ति, यथा गुरुणा ज्ञापितं तद्वदेव अहम् अत्र वच्मि। तदा तस्य तन्निमित्तं कः शब्दः उपयुज्यते? दिवालिया। तो तद् अनेन उक्तं किं? धनहीनः, धनहेलिया, किमपि घटेलिया, डुबेलिया, किमपि न उच्यते, किं? दिवालिया एव। तर्हि तादृशी कापि परम्परा आसीत्, तां परम्परां स्वीकृत्य अधुना अयं शब्दः संविधाने अपि लिखितं वर्तते। ऋणशोधनाशक्तः, एतस्य कृते संस्कृते शब्दः प्रदत्तः, किन्तु ऋणशोधनाशक्तः अस्य शब्दस्य अयमेव अर्थः इति कथं ज्ञास्यति? कोष्ठके तद् लेखनीयं, दोषाः परिहर्तव्याः, तादृशाः दोषाः न भवेयुः। पुनः कश्चन शब्दः वर्तते दावा करना। दावा करना इत्युक्ते
आज से इस संपत्ति पर मैं अपना दावा करता हूं, दावा ठोकता हूं इति। दावा ठोकना, दावा करना। तर्हि दावा इति औषधं करोमि नास्ति, तर्हि दावा किं करोमि? हाँ, तत्र संविधानस्य एते शब्दाः एव चिताः। ममत्वावेदनम् इति तत्र शब्दः प्रयुक्तः। ममत्वं वर्तते, अतः तन्निमित्तम् अहम् आवेदनं करोमि। तर्हि साक्षात् दीर्घतमः दीर्घतमं वाक्यं न भवेत् इतः, अतः एकः शब्दः ममत्वावेदनं। किन्तु प्रचलितः शब्दः न वर्तते। भवद्भिः केषुचित् अपि ग्रन्थेषु पठितवन्तः किं? न, भवन्तः न पठितवन्तः, अहमपि न पठितवान्। तर्हि अधुना संविधाने प्रयोगः वर्तते। तन्निमित्तं किं करणीयम्? अन्येपि जानीयुः। अतः एतस्य कोष्ठके प्रयोगः कुत्र वर्तते, किन्निमित्तं क्रियते तद् लिखतु। दिवालिया शब्दनिमित्तं मया वस्तुतः शब्द निर्माणस्य कापि प्रक्रिया वर्तते। केऽपि चर्चां कुर्युः, नो चेत् अहमेव अन्तिमकालांशात् प्राक् करिष्याम्येव। कथं नूतनाः शब्दाः निर्मीयेरन् इति, निर्मीयेरन्। तन्निमित्तं केचन सिद्धान्ताः, तान् सिद्धान्तान् स्वीकृत्य ये अधुना अनुवादं कृतवन्तः, तैः एते शब्दाः तत्र लिखिताः संविधाने। दावा करना, पुनः किमस्ति? जांच। जांच इति चिकित्सकस्य जांच अपि भवितुमर्हति। कि सीबीआई जांच चलति इति। अधुना जांच करना किमस्ति भो? पर्यवेक्षणं तद् सन्निकटम् अस्ति। तर्हि तर्हि अपि अन्वेषण ब्यूरो अन्वेषणमेव तु करोति, अनुसंधानं करोति, अन्वेषणं करोति। अन्वेषण ब्यूरो जांच करने गई है, केंद्रीय अन्वेषण ब्यूरो जांच के लिए वहां गई है। तर्हि अन्वेषण अन्वेषण ब्यूरो अन्वेषण के लिए गई है, तादृशः शब्दः नास्ति। अस्माभिः किं मूलाकृतौ भेदः न करणीयः, यथा लिखितं तद्वदेव अनुद्य दातव्यम्। तन्निमित्तं पुनः अत्र शब्दप्रयोगः करणीयः। परिपृच्छा इति शब्दः। पृच्छा पृच्छा परितः, अभितः परितः भवन्तः सूत्रं पठितवन्तः। तर्हि परिपृच्छा, तर्हि परिहारात्मकः कश्चन सिद्धान्तः वर्तते। सः निगदति यत् एतेषु प्रसङ्गेषु यदि भवान् नूतनानां शब्दानां प्रयोगं करोति चेत् ते शब्दाः सृष्टप्रयोगेषु भवेयुः। सृष्टप्रयोगाः के? आप्तवाक्यं वयं जानीमः, अन्यथा शास्त्रेषु स्युः। एते शास्त्रीयाः एव प्रायशः शास्त्रेषु कथम् आगमिष्यन्ति स्युः चेत् अस्माकं कदाचित् अवधानं न गतं स्यात्, अस्माभिः न पठितम्। अधुना करणीयं, तर्हि शब्दकोशस्य अन्वेषणं करणीयं। शब्दकोशेऽपि एते शब्दाः न सन्ति चेत् शब्दान् निर्माय पुनः वैज्ञानिकी तकनीकी शब्दावली आयोगः कश्चन वर्तते, जानन्ति सर्वे, तं प्रति प्रेषयन्तु। एतन्निमित्तं मया अयं शब्दः निर्मितः, भवतां कृते तद् किं करोति, तद् पेटेंट करोति, अनेन महोदयेन निर्मितं, कया रीत्या कथमिति तद् पेटेंट पत्रमपि भवद्भिः प्राप्स्यते। शब्दाः नूतनाः न सन्ति। कस्मिन् प्रसङ्गे समागच्छन्ति? परिहारस्य सन्ति। अस्तु, केचन इतोपि सामवेगिक समानतायाः सिद्धान्तः। संवेगः कः भवति? कालः तु ऊर्ध्वति केवलम्। अस्तु, संवेगः कः इत्युक्ते सर्वेपि स्थायी भावान् पठितवन्तः। स्थायी भावाः के? सर्वे जानन्ति। तर्हि स्थायी भावानाम् आधारेण शरीरे यद् तद् परिवर्तनं दृश्यते तदेव संवेगः इति। स्थायी भावः तद् मनोविज्ञाने तत्र कश्चन शब्दः वर्तते, तत्र तं शब्दं न स्वीकुर्मः। भवन्तः सर्वेपि स्थायी भावान् जानन्ति। स्थायी भावः, तत्र स्थायी भावानाम् आधारेण यत् शारीरिकं परिवर्तनं जायते तद्वर्तते संवेगः। तर्हि अत्र सामवेगिक समानतायाः सिद्धान्तः किं निगदति? केवलं शब्दानाम् अनुवादं न पर्याप्तः, अपितु मूलपाठे सन्निहिता सामवेगिकी अनुभूतिरपि उपस्थापनीया। अत्र वस्तुतः महत्तरं कष्टं जायते। अनुभूतिः तु आन्तरिकी भवति,
सर्वे जानन्ति। अनुभवः भवितुमर्हति, बाह्य प्रदर्शनात्मकः अपि भवितुमर्हति, व्यवहारः बाह्य प्रदर्शनात्मकः भवति, किन्तु अनुभूति फीलिंग शब्दः वर्तते। आन्तरिकी भवति बाह्या वा, अनुभूति कथं स्थापितुं शक्यते, उपस्थापितुं शक्यते भो। किन्तु अयं सिद्धान्तः निगदति यत् शब्दानां प्रयोग प्रसंगे वस्तुतः अवधानं कविना लेखकेन दत्तमासीत्। तर्हि कस्मिन् प्रसंगे कस्य शब्दस्य प्रयोगं करोति इति नायकानां लक्षणानि अस्माभिः पठितानि। नायकाः कति विधाः सन्ति? चतुर्विधाः। के? कथं प्रयोगः जायते? संवेगस्य प्रदर्शनस्य आधारेण। अधुना भीम वर्तते, भीमस्य कृते धीर ललित शब्दस्य प्रयोगः कर्तुं न शक्यते न वा? किमर्थं न कर्तुं शक्यते? तस्य संवेगः तादृशः न दृश्यते। संवेगः इत्युक्ते वेगवान् जायते, तादृशः न दृश्यते। अतः तादृशः नायकः सः न भवति। कीदृशः भवितुमर्हति तर्हि? धीर प्रशान्तः भवेत्। भवितुमर्हति? धीरोदात्तः भवेत्। अधुना धीरोदत्तस्य किमपि स्वरूपं न आगतं चेत् भवेत्, किन्तु तत्रैव विकल्पे सोऽपि लिखितः धीरोदत्तः अपि। तर्हि किं चेतव्यं? क ख ग घ। अत्र तर्हि भीमसेनः कीदृशः वर्तते? तदेव अनुभूतिः जानन्ति, ज्ञातवन्तः संवेगः कः इति। तर्हि स्थायी भावानाम् आधारेण यत् शारीरिकं परिवर्तनं दृश्यते तदेव परिवर्तनं वस्तुतः अत्र ध्यातव्यम्। शब्द प्रयोगे एते अंशाः अवश्यमेव स्वीकरणीयः। कपालिन् शब्दः वर्तते, क्वचिद् शिवः वर्तते। उभयोः प्रयोगः एकस्मिन्नेव अर्थे कर्तुं शक्यते किम्? कपालिन् इत्युक्ते शिवः एव। सम्यक् सपरिवारं कैलास शिखरे उपविष्टः वर्तते, सः शिवः भवितुमर्हति अथवा कपालिन् भवितुमर्हति। अधुना श्मशाने उद्धत नृत्यं प्रस्तौति नटराजराजो, सः शिवः वर्तते, कपालिन् किं वक्तुं शक्यते? अत्र संवेगः द्रष्टव्यः। संवेगस्य प्रदर्शनं करोति, एकत्र संवेगः पृथक्। अतः अयं सिद्धान्तः किं वदति? सांवेगिक समानतायाः सिद्धान्तः। शब्द प्रयोगे अस्य सिद्धान्तस्य वस्तुतः तद् प्रयोगः करणीयः। पुनः लक्ष्य भाषायाः व्याकरणस्य सिद्धान्तः। सर्वे सम्यक् अनुवादं कुर्वन्तः सन्ति इति यः भवतां तद् अस्माभिः पुस्तिकाः अपि दृष्टाः। एकं वाक्यमस्ति, एतस्य अनुवादः सर्वैरपि करणीयः। सर्वे न वक्तव्यं, लिखन्तु, विलिख्य अनुवादः करणीयः। हिन्द्याः प्रयोगः न स्यात्, तथापि केवलं संस्कृते लिखन्तु इति। दृश्यते पृष्ठे? यह उसकी बहन है, येन कृतं सः वक्तुं पारयति। एषा भवान्? अच्छा, अन्यः कश्चन? बालिकासु कापि कृतवती किम्? एषा? अस्तु, अन्यः? अन्या वा? मया विचारितं बालकः वदति एषा तस्याः अथवा बालिका वदेयुः अयं तस्य, तादृशं न भवति। अत्र तु वस्तुतः तस्य तस्याः इत्यस्य उल्लेखः नास्ति। अयम् उक्तवान् आदौ एषा तस्याः भगिनी वर्तते, अत एव अहं पृष्टवान् बालिकासु वदेत्। अयं तस्य भगिनी, एषा तस्य भगिनी, एषा उक्तवती एका। तर्हि तथा विभेदः करणीयः किम्? बालकैः बालिका लेखनी स्त्रीलिंगे करणीयः प्रयोगः, बालिकाभिः पुल्लिंगे तथा वर्तते न। तर्हि किं करणीयम्?
तदेव लक्ष्यभाषायाः सिद्धान्ताः अनुसर्तव्याः। अधुना परीक्षायाम् एतादृशः प्रश्नः समायाति। परीक्षायां यः निरीक्षकः वर्तते सः किमर्थं ज्ञापयति, तस्य कार्यमपि न भवति। तर्हि भवद्भिः समत्या एव उत्तरं लेखनीयं। किं लिखामः, पुल्लिङ्गे स्त्रीलिङ्गे अथवा उभयोः प्रयोगं कुरु। बहवः ह्यः कृतवन्तः आसन्। आदौ अन्यस्यां तद् शैली अन्यस्यां शैल्यां, नीचे पुनः अन्यस्यां शैल्यां वारद्वयं लिखितवन्तः। अत्र किं कुर्मः, स एव प्रसङ्गः अनुसर्तव्यः। तस्य तस्याः उभयमपि लिखतु यदि परीक्षायां वर्तते चेत्। नो चेत् यदि भवान् कथानकस्य गद्यांशस्य अथवा प्रसङ्गस्य अनुवादं करोति तर्हि आदौ प्रसङ्गः ज्ञेयः। अस्माभिः प्रथमतया एव चर्चा कृता, सम्पूर्णस्यापि अंशस्य अध्ययनम् आद्योपान्तं करणीयं। तेन प्रसङ्गः ज्ञायते यत् कः कदा किं कस्मिन् प्रसङ्गे कया रीत्या करोति शब्दस्य प्रयोगम्। तद आधारेण एव अनुवादः करणीयः। एषा तस्या अथवा एषा तस्य उभयत्र तद अवधेयं कस्मिन् लक्ष्यभाषायाः व्याकरणसिद्धं। पुनः एकं वाक्यम् अस्य वाक्यस्यापि सर्वे विलिख्य अनुवादं कुर्युः। लिखन्तु, सर्वे लिखन्तु। उन दोनों का घर यहीं पर है। यह कृतवान् स्यात् सः वदेत्। तयोः गृहम् अत्रैव अस्ति। उभयोः अपि गृहम् अत्रैव। तयोः उभयोः गृहम् अत्रैव। अत्र अवधेयं हिन्द्यां तु एतादृशी व्यवस्था नास्ति, एक दो केवलं, किन्तु संस्कृते उभशब्दस्यापि प्रयोगः वर्तते। पुनः अतएव उन पृथक् कृतं, दोनों पृथक् कृतं, तादृशः प्रसंगः अत्र वर्तते। तर्हि हिंदी भाषायाम् उक्तं चेत् उन दोनों का घर यहीं पर है। यदि संस्कृते तयोः गृहम् अत्रैव वर्तते तदस्थाने किम् अस्माभिः लेखनीयं, तयोः उभयोः गृहम्। तयोः अपि वक्तव्यं लेखनीयम्, उभयोः अपि लेखनीयं। किमर्थं, यतोहि शब्दशः मूलाकृतौ भेदः न करणीयः। कुत्र एतस्य अंशस्य अध्ययनं कर्तुं शक्यते, आचार्य राधावल्लभ त्रिपाठी महोदयानां पुस्तकं वर्तते अनुवादशास्त्रमिति, तद् अध्येतुं शक्यते। एतन्निमित्तं बहुत्र वैयाकरणाः तु वदन्ति केवलं तयोः इत्यनेन कार्यं चलति, उभयोः इत्यस्य का आवश्यकता, कार्यं चलितुं शक्नोति। किन्तु अनुवादप्रसङ्गे अस्माभिः अवधेयं यत् वस्तुतः शब्दाः न त्यक्तव्याः यथा शक्यम्। तर्हि लक्ष्यभाषायाः व्याकरणस्य सिद्धान्तः। पुनः एकं वाक्यम् इतोपि किमस्ति, सर्वे विलिख्य एव उत्तरं दद्युः। माँ ने बच्चे को फल खिलाया। आदौ लिखन्तु सर्वे। स्वकीयं लिखन्तु, केवलं लिखितवन्तः वदन्तु अधुना। अत्र समूहेऽस्मिन् मया उक्तं बहवः तु लघवः अपि सन्ति। अस्माकम् अध्यापिका वर्तते, सहकर्मिणः अपि सन्ति अध्यापकाः। यदि क्वचित् तथा स्यात् चेत् भवन्तः सुखेन निर्दिशन्तु मामपि। माता बालं फलम् अखाद्यत। अखाद्यत, अस्तु। तावत् भवान् इतोपि मघवामूलं बिडौजाटिकां किमर्थं इतोपि सरलं करोतु। ह्यः भवद्भिः पठितवती। पुनः वाक्यं वदतु। माता बालं फलं खादयितवती। हाँ, भोजितवती। किं वाक्यं पूर्णं वदतु। माता बालकं फलं भोजयति। अन्यः हाँ वदतु, कः वदति।
हाँ वदतु महोदय, उत्थाय वदतु एकवारं, किं वदति? नो चेत् उपविश्य, हाँ वदतु वदतु। अत्र अखादयत प्रयोगः मास्तु, इतोपि सरलं करोतु। उभयत्र एकत्र भुज धातोः प्रयोगः करणीयः, अपरत्र खाद् धातोः। किन्तु बाल शब्दः वर्तते अत्र, एकत्र बालेन एकत्र बालं, कुत्र कथं भवितुमर्हति? यदि भुज धातोः प्रयोगः क्रियते चेत् माता शिशुं बालं वा भोजन फलं भोजयति। खाद् धातोः प्रयोगः क्रियते चेत् बाल शब्दे अधुना का विभक्तिः भवेत्? हाँ द्वितीया अथवा तृतीया? हाँ वदतु, वाक्यं पूर्णं वदतु। भवती एव द्वितीयां विलिख्य उक्तवती आसीत्। वदतु, उत्तमं, पूर्णं वाक्यं वदतु, तृतीयाम् उपयुज्य वदतु। माता बालेन फलं खाद्यते। भुज अस्ति चेत् माता बालं शिशुं वा फलं भोजयति। तर्हि कीदृश अत्र लक्ष्य व्याकरणस्य ये नियमाः सन्ति, प्रयोगस्य या शैली वर्तते तां शैलीम् अनुसृत्य एव पुनः अत्रापि भुज शब्दोऽपि वर्तते, खाद् शब्दोऽपि, धातु प्रयोगः यथा वर्तते तथा एव अस्माभिः अनुसर्तव्यः। किं वदति लक्ष्य व्याकरणस्य सिद्धान्तः? अस्माभिः आहत्य षड् सिद्धान्ताः अत्र अवलोकिताः। कस्मिन् प्रसङ्गे? अनुवाद प्रसङ्गे। अधुना प्रकाराः अपि कियान् कालः वर्तते? साक्षात् पश्यामः, नो चेत् अग्रे कदाचित् विस्तारं कर्तुं शक्नुमः। शब्दानुवादः साक्षात् अग्रे। अधुना यावत् अस्माभिः सिद्धान्तः अधीतः, अनुवादस्य सिद्धान्ताः केचन आसन्। अधुना प्रकाराणां विषये अग्रे सरामः। अनुवादस्य प्रकाराः के? सर्वादौ वर्तते शब्दानुवादः। यथा अस्माभिः उन दोनों उभयमपि आसीत्, तर्हि परीक्षायां यदि तादृशः प्रश्नः वर्तते अथवा यह उसकी बहन है, परीक्षायां पृष्टं चेत् तत्र शब्दानुवादः करणीयः एव। शब्दानुवादः इत्युक्ते शुद्धतापि स्यात्, स्पष्टतापि स्यात्। किं हिन्द्यां वदति, प्रश्नः कः आसीत्, पुनः अनुवादे सति अधुना स्पष्टता जायते न वा इति स्वयं ज्ञातव्यं। शब्दस्य स्थाने शब्दः स्थापनीयः, किन्तु अवधेयम् अर्थबोधः जायेत सारल्येन। ते सिद्धान्ताः सर्वेपि अत्र आनेतव्याः, अनुसर्तव्याः। आनन्ददायकता अपि भवेत्। शब्दानुवादः। पुनः द्वितीयः भावानुवादः। कुत्र क्रियते? कथा प्रसंगे, पुनः काव्यानुवाद प्रसंगे भावानुवादः एव कर्तुं शक्यते चेत् वरम्। नो चेत् यदि शब्दानुवादः क्रियते चेत् कदाचित् ग्रन्थकर्तुः यः आशयः वर्तते सः आशयः तया रीत्या एव न समागच्छति। उदाहरणार्थम् अस्माभिः सामवेगिक समानतायाः सिद्धान्तः दृष्टः। तर्हि यद्यपि संवेगानां तद्वदेव उपस्थापनम् अन्यासु भाषासु नैव कर्तुं शक्यते, किन्तु तत्र अवधेयं यत् भावस्तु समागच्छेदेव। तर्हि कथानुवाद प्रसंगे, काव्यानुवाद प्रसंगे अथवा कस्यचित् ग्रन्थस्य साहित्यस्य वा अनुवाद प्रसंगे अस्माभिः भावानुवादः एव करणीयः, न तु शब्दानुवादः। पुनः वर्तते विस्तरानुवादः। विस्तरानुवादः कुत्र क्रियते? यथा निबन्धे अथवा व्याख्याने एते शब्दाः सन्ति, एतेषां शब्दानां स्पष्टीकरणार्थं विस्तारः क्रियते खलु। हिंदी भाषायाः एव शब्दाः भवेयुः, संस्कृते अनूद्य वयम् अत्र प्रयोगं कुर्मः। प्रयोगे सति विस्तारः अपेक्षते। कथानकस्य अंशस्य परीक्षायामपि क्रियते।
चरित्र चित्रणं करणीयम् इति प्रश्नः समायाति। तद् भवति किं क्रियते? व्याख्यानमेव क्रियते। तर्हि व्याख्यान प्रसंगे निबंध लेखन प्रसंगे किं क्रियते? विस्तरानुवादः। पुनः संक्षेपानुवादः समकालिके अनुवादे। अस्माभिः यथा उदाहरणं स्वीकृतं फ्रांस देशस्य यात्रा, तर्हि तत्र यः विचारान् प्रस्तौति पुनः यः शृणोति उभौ अपि समानां भाषां न जानीतः। एकः फ्रांसीस् भाषायां फ्रेंच भाषायां वदति, अपरः हिंदी भाषायाम् अवगन्तुं पारयति। तर्हि मध्ये एकः भवति, सः कः भवति? अनुवादकः। सः यदि भावानुवादः शब्दानुवादः कुर्यात् चेत् बहवः अंशाः ततः निर्गच्छेयुः। सः किं करोति? समकालिकः प्रसङ्गः संक्षेपानुवादः। तस्य आशयः कः इति अन्यस्यां भाषायां प्रस्तौति। अनेन इदमेव उक्तम् इति। सः किञ्चित् विरामं स्वीकरोति अथवा साक्षात् चलति। अधुना मशीन् लर्निङ्ग् वर्तते, अत्रापि संक्षेपानुवादस्यैव आश्रयणं क्रियते। साक्षात् संसदि भवन्तः श्रुतवन्तः दृष्टवन्तः बहुषु भाषासु कार्यं भवति। IIT मध्ये अथवा IIM मध्ये बहवः स्वभाषायामेव विषयान् शृण्वन्ति पठन्ति। तत्र किं भवति? साक्षात् समकालिकः अनुवादः वर्तते। अतः अस्मिन् प्रसंगे संक्षेपानुवादः क्रियते। पुनः संग्रहानुवादः अत्र अनवधानतावशात् अनुवादः नवादः इति जातम्। अनुवादः एव भवद्भिः लेखनीयः। संग्रहानुवादः ऐतिह्यवृत्तस्यानुवादप्रसङ्गे किमपि इतिवृत्तान्तं वर्तते, केनापि तस्मिन् समये कस्यचित् शब्दस्य प्रयोगः कृतः आसीत्, अधुना न चलति। यथा अत्र झकारः लिख्यते, द्विधा लिख्यते, सर्वे जानन्ति, परिचिताः? कश्चन तादृशस्तु नास्ति न जानीयात्। द्विधा लिख्यते, किन्तु अधुना इदानीन्तन काले ये यानि पुस्तकानि समागच्छन्ति तेषु समानता वर्तते। तर्हि यदि 100 वर्षात् प्राक् कस्यचित् ग्रन्थस्य अंशः अधुना अनुद्यते चेत् तस्मिन् स्थाने स एव अंशः संग्रहणीयः इति संग्रहानुवादः। अकारस्य प्रयोगः, अकारस्यापि लेखनं द्विधा वर्तते, सर्वैरपि दृष्टं स्यात्। तर्हि अधुना तदवधेयं यत् यदि ऐतिह्यवृत्तस्य अनुवादः क्रियते चेत् किं? त एव अंशाः, त एव शब्दाः, अक्षराः, त एव प्रकाराः अत्र प्रस्तुतव्याः। तदा एव संग्रहानुवादः भवितुमर्हति। अन्यथा किं? भवतां स्वकीयं तत्र अभिमतं समागच्छति। मातृका प्रसङ्गे सत्यम् उत्तमं। पुनः व्यावसायिक अनुवादः इति वयं जानीमः, प्रचार प्रसारस्य सारल्यार्थं क्रियते। इतोपि केचन अंशाः सन्ति, साक्षात् अग्रे सरामः। स्वतन्त्र अनुवादः, अत्र अनुवादकस्य स्वतन्त्रता भवति। सः सम्पूर्णम् इतिवृत्तम् अधीत्य पञ्चक्षणाभ्यन्तरे सम्पूर्णं वृत्तान्तम् अधीत्य अधुना प्रस्तौति एतस्य सारांशः कः। अधुना यथा राष्ट्रीय शिक्षा नीतिः समागता, तद् अधीत्य कश्चन आगत्य संस्कृते प्रस्तौति शिक्षा नीत्यां के अंशाः कथं सन्ति। सः स्वतन्त्रः वर्तते, यतोहि 100 पृष्ठात्मकं वृत्तं तु तेन अधीतं। प्रति अंशस्य अनुवादः न प्रस्तूयते, स्वतन्त्रः वर्तते। केचन अंशाः ततः स्वीकृताः, यथा तथा तस्य अनुवादः विहितः। अधुना 30 निमेषेषु 1 होराभ्यन्तरे वा तत् प्रस्तुतव्यमिति। तर्हि तत्र तस्य स्वतन्त्रता भवति। पुनः यन्त्रानुवाद, मशीन लर्निंग, यथा चैट जीपीटी, अग्रे अस्माभिः चर्चा करिष्यते, अथवा भवन्तः गूगल ट्रांसलेशन इत्यस्य उपयोगं कुर्वन्ति। तदेव सद् वस्तुतः 30% यावत् सम्यक् करोति इति ममाभिमतं। 70% इत्थमेव यथा तथा करोति इति। पुनः राजनयिकानाम् अनुवादः भवति, डिप्लोमेसी यद् भवति तद् जानन्ति सर्वे। तयेव शब्दाः तत्र प्रयोक्तव्याः भवन्ति, येषां शब्दानां तद् भौगोलिकरीत्या प्रभावः समागच्छेत्। ग्लोबलाइज ये शब्दाः सन्ति, तेषां शब्दानामेव अत्र प्रयोगः क्रियते। अधुना टैरिफ इति, टैरिफ इत्युक्ते भवन्तः मोबाइल रिचार्ज इत्युक्ते टैरिफ, किं टैरिफ इति? तर्हि तादृशानां शब्दानां प्रयोगप्रसङ्गे राजनयिकानुवादः क्रियते।
कार्यालय प्रसंगे अपि एते शब्दाः एते अस्यैव अनुवाद अस्याः शैल्याः एव प्रयोगः क्रियते। आधुनिक केचन सिद्धान्ताः अनुवादस्य सन्ति, विस्तारं न कुर्मः। ये आधुनिकाः सन्ति ते वदन्ति अर्थसम्प्रेषणस्य सिद्धान्तः इत्युक्ते अर्थः सम्यक् सम्प्रेषणीयः, व्याख्यानस्य पुनः कूटाङ्कनस्य सिद्धान्तः किमपि अधुना एतद् HP निमित्तम् एतैः लिखितम् अनुवादः एव वर्तते। अत्र किं लिखितं केवलं डॉट डॉट, एतत् किं पुनः कूटाङ्कनं कृतम्। आदौ किमपि अन्यत् आसीत्, महेन्द्र इत्यस्य लोगो परिवर्तितम्, अधुना तत् किमस्ति पुनः कूटाङ्कनम्, अनुवादः एव किन्तु स्वरूपं किञ्चित् परिवर्तितं। पुनः तुल्यता सिद्धान्तः इति आधुनिक सिद्धान्तः, कालः लभ्यते चेत् कदापि। अन्ते वस्तुतः अस्माभिः अवधेयं, सिडनी प्रेसी महोदयः वर्तते, सः किं लिखति, सः लिखति ideas can be translated but not the word and their association। कश्चन विचारं यदि दत्तवान् तस्य अनुवादः कर्तुं शक्यते, किन्तु साक्षात् यः शब्दः प्रस्तुतः तस्य शब्दस्य तस्यां भाषायां कः अर्थः आसीत्, पुनः केन च सह साहचर्यता आसीत् तद् वक्तुं न पारयामः इति। अन्तिमं लक्ष्यं किं भवति, अनुवादः वस्तु एव आदौ अनुवादकानां स्थितिः समाजे समीचीना नास्ति। अनुवादकाः ते भवन्ति स्म ये स्वकीयां रचनां प्रस्तोतुं न शक्नुवन्ति स्म इति। पुनः तद् अत्र इतोपि एकः अंशः, अ बुक कैन नेवर बी ट्रांसलेटेड परफेक्टली, इट कैन ओनली बी ट्रांसलेटेड adequately and the translation are better than the book occasionally। यदा ओकेशन भवति खलु, उत्सवाः भवन्ति तर्हि भवन्तः कदापि सम्यक् वस्त्रं धृत्वा परिधानं धृत्वा समागच्छति, तद्वदेव यदा कदा भवितुमर्हति यत् अनुवादः मूलकृतिः वर्तते तस्मादपि अधिकं सुन्दरं व्यवस्थितम् उपयुक्तं वा भवेत्, किन्तु सर्वदा तथा न भवितुम् अर्हति इति अत्र इंडियन एक्सप्रेस मध्ये लिखितमासीत् अनुवाद प्रसंगे मया अन्तर्जालात् एतत् स्वीकृतम्। अस्तु, धन्यवादः। एते अपि आम् अनुस्यूताः सन्ति, तेपि तथ्यानुवादः वस्तुतः शब्दानुवादे एव अनुस्यूताः। तथ्यम् इत्युक्ते अक्षर अस्माभिः चर्चा कृता झकारस्य अकारस्य सन्दर्भे यत् तद् ऐतिह्य संग्रहणं वर्तते, यथा वृत्तं वर्तते तद्वदेव अनुवादः प्रस्तुतव्यः। उत्तमं छायानुवादः वर्तते, स्वरूपम् एव लिख्यते। एते अंशाः अनुवादक वस्तुतः आचार्य यथा भवन्तः परिचिताः सन्ति, द्विवर्षात्मकः पाठ्यक्रमः चलति अनुवादस्य कृते। MA अनुवाद अस्माकं तिरुपति विश्वविद्यालये अपि प्रस्तौति तत्। तर्हि वर्षद्वयात्मके काले अस्माभिः अनुवादस्य सिद्धान्ताः पठनीयाः भवन्ति। अधुना तु एकहोराभ्यन्तरे पठ्यते, अतः यथाशक्यम् अत्र विषयाः स्वीकृताः। केचन इतोपि एते अन्तिमः तथा नास्ति, इतोपि अंशाः विस्तृताः भवितुम् अर्हन्ति। अस्तु, धन्यवादः। किमपि प्रष्टव्यं किमपि? धन्यवादः। डॉक्टर अनुप कुमार पांडे, धन्यवाद। धन्यवादः।